श्रीमन्नारायणीयं दशकं 66 उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपिता जगात वाममिव गगणघं मुनिनिवहं श्रावयितुं जगितकुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणी मेणि दृशः परं दीनाः मामा करुणा सिन्धो परित्यजेत्यतिशिरं विलेपुस्ताः तासां रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुना पुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्दलसत् सुन्दर यमुना तटान्तवीतिक्षु गोपी जनेतरीयैर् आपादित संस्तरे न्यषीदस्त्वम् सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गनालोकमाकुलीचकृषे वासोहरणदिने यद्वासोहरणं प्रदिश्रुतं तासां तदभिविभो रसविवशः स्वान्तानां कान्तः सुब्रुवाम ददा कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपादोजं नन्दसुतत्वां त्रिजगत् सुन्दर उपगुह्यं नन्दिता बालाः विरहेश्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधातुङ्गपयोधर साधु परिरम्भलोलुभात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान् श्री हरये नमः श्री पोन्नु गुरुवायूरप्पने शरणं श्री चोटाणिकरे भगवती अम्मये शरणं आनंद चिन्मयने शरणं नारायण अखिल गुरु भगवन्नमस्ते सर्वत्र गोविंद नाम संकीर्तनं गोविंदा गोविंदा।